वैवस्वदाख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुदोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरातवृथा प्रसादं येनास्य याचनमृतेऽभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमतो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिं तत्रादपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं मृतश्च स नृपेण परार्तिशीलो मन्दं जगाम यमुनां नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिः ददत दिव्यदृशा विजानन् क्षिप्यन् कृदोत्त्रिदजडो विददान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष्य नृपतिर्न पदाश्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्जम् तत्कालचक्रमतिलङ्क्यदीत्यपास्तः सर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादो राजापसृत्य भवदस्त्रमसावनोषीत् चक्रे गते मुनिर्दातकिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च संशन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि तदोऽभिदृढं रथोऽभूत् सायुज्यमाप च समां पवनेशपायाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।